भक्तारमवतु अवतु माम् अवतु भक्तारम्। ओम शांति शांति शांतिः। श्यामापूर्वरूपं सिद्धोत्तररूपं प्रजासन्धिः प्रजननगं नन्दानम् इत्ययि प्रजम् अदाध्यात्मम् अदराहनुपुरम्। एवं मां ब्रह्मचारिणः तादरायन्तु सर्वदा स्वाहा। प्रतिवेशोऽसि प्रमापाहि प्रमापद्यत्व भूर्भुवस्सु हरिदिवा विमहीयन्ते पक्पूरिदिवै प्राणः भुवैद्यपानः सुहरिदिव्यानः भवैजन्ना अन्नेन वाव सर्वे प्राणोमिति ब्रह्म ओमिति अहं सर्वम् ओमित्येतदनुवृद्धिः मम आप्यो श्रावयन्ति ओमिति सामानि गायन्ति ओं सोमिति प्रवर्तीर्सङ्गोर्वेदानुवचनम् वेदमुजाचार्यं देवासिनमनुधास्ति सत्यं वद तन्मञ्जर स्वाध्यायान्मात्रमतः आचार्यादेषु एतत्र ब्राह्मणाः सम्भर्षिणः युक्ता आयुक्ताः अनुष्या धर्मकामास्युः यदा तेषु वर्तेरन् तदा तेषु वर्तेताः। ओम शांति शांति शांतिः। ब्रह्मविदाप्नोति पराम् तदेशायुगः सत्यं ज्ञानमनन्तं ब्रह्म यो वेदधीरं गुहायां परमेश श्लोको भवति अन्नात् वै प्रजारङ्गे अधो अन्नेनैव जीवन्ति अदैनमपि यजन्तः प्राण एव शिरः ज्ञानो दक्षिणः पक्षः अपान उत्तरः पक्षः आकाश आत्मा पृथिवी तुच्छं प्रतिष्ठा तदप्येष श्लोको भवति। प्राणं देव अनुप्रविशदा अन्वयं पुरुषविदः तस्य श्रद्धैव शिरः उदं दक्षिणः पक्षः सत्यमुत्तरः पक्षः योग आत्मा मखपुरुषं प्रतिष्ठा तदप्येष श्लोको भवति। गच्छन गच्छति आहो विद्वानं लोकमेय गच्छति समं स्वर्गा